ॐ अरुणां करुणातरङ्गिताक्षीं धुरवासां कुशपुष्पपादाभाम् अनिमादिपदां मयूखेभमत्येव विभावदे भवानीं ध्याजेत्पद्मासनस्तां विकसितवदनां पद्मपत्रायवाक्षीं हेमाभां पीतवस्त्रां करगलितरसद्धेमुग्मां वराङ्गीं सर्वालङ्कारयुक्तां सततमभयतां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्रीं सकुङ्कुमविलेपनामलिकचुम्बिकस्तूरिकां समन्दहसितेक्षणां सजरतापवासाङ्कुशाम् अशेषजनमोहिनीमरुणमाल्यभूषाम्बरां जवाकुसुमभासुरां तपविदौ स्मरेदम्बिकाम्। ॐ ऐं श्रीं श्रीं श्रीमातृ नमः। श्रीललितात्रिपुरसुन्दरीवरभट्टारकादेवीं आवाहयामि। आवाहनार्थान् पुष्पान् समर्पयामि। ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः। ॐ आपोस्तानजोस्तान ऊर्जलधातना भाजेदेवनः उषतिर्वान्द्रः तस्मादन्तमावोजस्य आपो धनयधातनादिभोगस्नानन्दुपजामि स्नानान्दुद्धआगमनीं समर्पयामि। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजदष्टदां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देजं गामश्वं पुरुषाहम् अश्वपूर्वां रथमत्यां हस्तिनादप्रबोधिनीं त्रियं देवीमुपह्वयेष्टेर्मा देवेषु यदाम् कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियम् चन्द्रां प्रभासां यदाज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणमहं प्रवर्त्य लक्ष्मेर्मेनस्य तां त्वां वृणे। आदित्यवर्णे तपसोऽधिमातो वनस्पतिस्थो वृक्षोदकल्पः तस्य फलानि तपसानुगन्तु मायान्तरायाश्च माह्या लक्ष्मीः उपैतु मां देवदकः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे। सुद्विभासामलां ज्येष्ठां लक्ष्मीर्णाददाम्यहम् अभूतिमसमृद्धिं च सर्वार्निर्नुद मे गृहात् बन्धद्वारां दुरागृहां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वयेष्वयम् मनसः काममाकोतिं वासः सत्याधीमहि पशूनां रूपमन्नस्य मयश्रेश्रेदां यशः श्रद्धमेन प्रजा भूता मयि सम्भवगर्भमा श्रियं वासदमे कुले मातरं पद्ममालिनीम् आपृष्टार्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्नोऽश्वान् विन्देयं पुरुषाहम् यस्सुरिः प्रयतो भूत्वा भूयादाद्यमन्वहम् प्रियः पञ्चदशर्चञ्च श्रीरामस्य पञ्चजेत् आनन्दः कर्धमश्चैव चिक्लीत इति विश्रुताः अषयश्च प्रजः पुत्राष्टयं श्रीदेवी देवता पद्मानने पद्मपूरो पद्माक्षी पद्मसम्भवे त्वं मां भजस्व पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदा इदगोदानी धनदादी महाधने। धनं मे जुहतां देवीम् अकामार्थसिद्धये पुत्रपौत्रधनं धान्यं हस्त्यश्मागाविघोरकम् प्रजानां भवसि माता आयुष्मन्तं करोतु माम्। चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रीअमीश्वरीं चन्द्रसूर्याग्निदर्भाभां श्रीमहालक्ष्मीर्मुपास्महे। धनमग्निर्धनं वायुर्धनं सूर्योधनं वसु धनमिन्द्र बृहस्पतिर्वरुणं धनमस्मदे। वैनतेजभौमं पिबसोमं पिबतु वृत्रः शोभं धनस्य शोभिनो मह्यं ददातु शोभिनी। न क्रोधो न मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा। वरजं दिवोभ्रस्मविद्युतः रोहं तु सर्ववेदान्यवब्रह्मद्विषोदहे। पद्मप्रजे पद्मिनि पद्महस्ते पद्मालये पद्मदलाजदाक्षी विश्वप्रजे विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व। या सा पद्मासनस्था विपुलकटितटी पद्मपत्रायदाक्षी गम्भीरा पत्तनाभिस्तनभरनुमिता शुभ्रवस्त्रोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिघनकथितैः स्नाविदाहेन कुम्भैः। नित्यहंसा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्यदुत्ताम्। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षाब्धविभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रजां। सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मीर्सरस्वती श्रियर्लक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा। वराङ्कुशोवादमभिद्राङ्करैर्वहंसीं कमलासनस्तां बालार्ककोटिप्रतिभां त्रिनेत्रां अजयम्बां जगदीश्वरीं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधये शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते। महादेव्ये च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ॐ जातवेदसे स्मपासो यतो निदहाति वेदः स नः परुषगतिवृत्तानि विश्वानादेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तवसा ज्वलन्तीं वैरोधनीं ब्रह्मफलेषु दुस्तां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसुतरसे नमः। अग्ने त्वं पारजानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा तूश्च पृथिवे बहुलान पूर्वे भवतोकायतनजातसंयोः विश्वानि नो दुर्गः जातवेदस्सिन्धुन्ननागादुरिधातिपुरुषी अग्ने अत्रिवन्मनसा घ्नानोऽद्यविधातनूनाम् पृतनाजितगुं सहमानमुग्रमुग्रं हुवेम परमासभस्तादु स नः परुषगति दुर्गाणि विस्माक्षामर्देवो अतिदुरितात्यग्निः रत्नोषि गमेभ्यो अर्भरेषु घनाश्च होदानव्यच्छहत्सि स्वाञ्चाग्नजनुपं विप्रदस्मास्मभ्यं च सौभगमायजस्व गोभिरतुष्टमदिजोऽनुषक्तं दवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोक इह मादन्ताम्। कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गः प्रचोदयात्। ॐ या देवी मधुकैटभप्रमथिनी या माहिषोन्मोदिनी या धूम्रेक्षणगन्धमुण्डगमनी या रक्तबीजासिनी या शुम्भादिनिशुम्भदैत्यशमनी या सिद्धलक्ष्मीः परा सा चण्डी नवकोटिशक्तिसहिता मां पातु विश्वेश्वरी। मातर्मे मधुकैटभक्तिमहिषप्राणापहारोग्यमे हेलानिर्मितधूम्रलोचनपदे चण्डमुण्डार्थिनी। श्लेषेतुरक्तभेदे निशुम्भावहे शुम्भत्वं सिनिसंहरा सुदुरितं दुर्गे नमस्तेऽम्बिके। ॐ शान्तिः शान्तिः शान्तिः।